Start. Jai Guru Datta. My name is Adya. My mother's name is Geetu Maheshwari, and my father's name is Sanjay Kothari. My teacher's name is Purnima Ma'am. Today I am going to recite chapter 10. ओम श्री कृष्णाय परमात्मने नमः। अथ दशमोऽध्यायः विभूति योगः। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमान् वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजं मनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समत्येषु सर्वपापे प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमा सुखं दुःखं भवो भावः भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तत मद्भावा मानसा जाताः येषां लोका इमाः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतं सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वप्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषः शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षीनारदस्ततः असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्धृतं मन्ये यन्मा वदसि केशव न हि ते भगवन् वेत्तिं विदुर्देवानदानवः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिर्भिर्लोकान् इमां त्वं व्याप्य तिष्ठसि श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः कथं विद्यामहं योगिन् कथं विद्यामहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽस्मि भगवन्मया विस्तरेणात्मना योगं विभूतिं च जनार्दन भूय कथय तृप्तिः शृण्वतो नास्ति मेऽमृतं श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यत कुरुक्षेत्र नश्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमां मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां समवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वेदेषु अक्षरक्षसां वसुना पावकश्चास्मि मेरुशिखरिणामहं पुरोदसां च मुख्यं मां विद्धि मामं विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्छ्रेश्रव समश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नाराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि गन्धर्पः सर्पानामस्मि वासुकिः
अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यं हासयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्दोऽहं वैनते यक्षपक्षिणां पवतामस्मि रामः शस्त्रभृतामहं जशानां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणां मादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्यानां वादप्रवदतामहम् अक्षराणां मकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयकामः धाताहं विश्वतोमुखं मृत्युः सर्वहरश्चाहं मुद्भवश्च भविष्यतां कीर्तिश्रीवाक्षनारीणां स्मृतिर्मेधा धृतिः क्षमा बृहस्ताम तथा साम्ना गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः धूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वः सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जगीषितां मौनं चैवास्मि गुह्यानं वादप्रवदतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्मि विना यत् स्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तः विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदोर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नं मेकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः. Many places Visarga you didn't say clearly, Adya. You left Visarga, like you didn't pronounce it. And then like Vedanam. What is the word? Vedanam. वेदानां समवेदोऽस्मि Sama. वेदानां Sama वस्मि is wrong. Sama Vedosmi. There are so many like small letter changes are there actually. Otherwise good. Okay. Wait until recording stops.